अथ भावागमस्थलम् भावचिन्हानि विदुषो भावचिह्नानि विदुषो यानि सन्ति विरागिणः यानि सन्ति विरागिणः तानि भावागमत्वेन तानि भावानि वर्तन्ते सर्वदेहिनां वर्तन्ते सर्वदेहिनां शिवोऽहमिति भावोऽपि शिवोऽहमिति भावोऽपि शिवतापत्तिकारणम् शिवतापत्तिकारणम् न ज्ञानमात्रं न चारो न ज्ञानमात्रं न चारो भावयुक्तः शिवो भवेत् भावयुक्तः शिवो भवेत् नानं वस्तु परिच्छेद ज्ञानं वस्तु परिच्छेदो ध्यानं तद्भावकारणम् ध्यानं तद्भावकारणम् तस्मात् ज्ञाते महादेवे तस्मात् ज्ञाते महादेवे ध्यानयुक्तम् भवेत् सुधीः ध्यानयुक्तो भवेत् सुधीः अन्तर्बहिश्च सर्वत्रा अन्तर्बहिश्च सर्वत्रा परिपूर्णम् महेश्वरम् परिपूर्णम् महेश्वरम् भावयेत् परमानन्द परमानन्द लब्धये पण्डितोत्तमः लब्धये पण्डितोत्तमः अर्थहीनायथा वाणी अर्थहीनायथा वा पतिः नायथा सति पतिः नायथा सति श्रुतिः बुद्धिः श्रुतिः बुद्धिः भावहीना तथा क्रिया भावहीना तथा क्रिया चक्षुर्हीना यथा ुर्हि यथा रूपम् न किञ्चिद् वीक्षितुम् क्षमः न किञ्चिद् वीक्षितुम् क्षमः भावहीनस्तथा योगी भावहीनस्तथा योगी न शिवम् द्रष्टुमीश्वरः न शिवम् द्रष्टुमीश्वरः भावशुद्धेन मनसा भावशुद्धेन मनसा पूजयेत् परमेष्ठिनम् पूजयेत् परमेष्ठिनम् भावहीनां न गृह्णाति भावहीनां न गृह्णाति पूजाम् सुमहतीमपि पूजाम् सुमहतिमपि नैरन्तर्येण सम्पन्ने नैरन्तर्येण सम्पन्ने भावे ध्यातुम् शिवं प्रति भावे ध्यातुम् शिवम् प्रति तद्भावो जायते यद्वत् तद्भावो जायते यद्वत् कृमे कीटस्य चिन्तनात् कृमेः कीटस्य चिन्तनात् निष्कलङ्कं निराकारम् निष्कलङ्कं निराकारम् परब्रह्म शिवाभिधम् परब्रह्म शिवाभिधम् निर्ध्यातुमसमर्थोऽपि निर्ध्यातुमसमर्थोऽपि तद्विभूतिम् विभावयेत् तद्विभूतिम् विभावयेत् इति भावागमस्थलम्